अथ श्रीसुमध्वविजयः षष्ठः सर्गः। ऐतरेयमथ किञ्चन सूक्तं सूचयन् सदसि तत्र गरिष्ठः। श्रोतुमिच्छति सभा भगवद्भ्यः सूक्तभावमिति तावदुवाच। वर्णसौष्ठवगरिष्ठमतूर्णं तुल्यमात्रमतिमात्रसुलक्ष्मा व्यूढहृज्जलदघोषममुष्योच्चारणं विदधदभ्यधितार्थम्। लक्षणान्विततया वचनेऽस्मिन् देवता गुरुमसावतिशेते। मानमित्यपि विधाय धिया ते तत्तु सूक्तमपरार्थमवोचन्। स्यात्तथेत्थमपि सम्भवितार्थस्त्र्यर्थतां श्रुतिषु वित्तदशार्थम्। भारतं ननु शतार्थमपि स्याद्वैष्णवं पदसहस्रतयं हि। इत्युदीरयति विस्तृतचित्ते भूसुरा इह जिगीषवयेनम्। ऊचुरर्थशतकं हरिनाम्नां वर्ण्यतामिति सहासमुखास्ते। वर्णयामि सर्वतो न शकने भद्रमावोदा विश्वतो न शकने पुण्यमावोदा मह्यं सह कुटुम्बिने महाजन्मस्कुर्वाणाय शुभजन्मभिक्षमाणाय अद्य संकल्परीत्या सग्रहमकाम ओम महागणपति पुरस्सर मृत्युंजय देवता पुरस्सर ऐन्द्रिशान्त्याख्येन क्रमण पुण्याः भवन्तो प्रभवन्तो अस्तु पुण्याहम् ऐन्द्रिशान्त्याख्येन क्रमण पुण्याहं भवन्तो प्रभवन्तो अस्तु पुण्याहम् ऐन्द्रिशान्त्याख्येन क्रमण पुण्याहं भवन्तो प्रभवन्तो अस्तु पुण्याहम् अस्तु पुण्याहम् मिने च कवचने च नमः श्रुताय सुतसेनाय च नमो दुन्दुभ्याय हनन्याय च नमो दृष्टवेश प्रमृषाय नमो दूताय।